शङ्कर नित्यम् दारापत्यं क्षेत्रं वित्तं देहं गेहं सर्वमनित्यम् इति परिभावय सर्वमसारं गर्भविकृत्या स्वप्नविचारम् मलवैचित्र्ये पुनरावृत्तिः पुररपि जननी जठरोत्पत्तिः पुनराप्यासाकुलितं जठटं किं न हि मुचंसि कथये चित्तम् मायाकल्पितमैन्द्रं जालं न हि तत्सत्यं दृष्टिविकारं ज्ञाते तत्त्वे सर्वमसारं मा कुरु विषयविचारम् रज्जौ सर्पभ्रमणारोपः तत्त्वब्रह्मणि जगदारोपः मिथ्या माया मोहविकारं मनसि विचारय वारं वारम् अध्वरकोटि गङ्गागमनं कुरुते योगं चेन्द्रियदमनं ज्ञानविहीनः सर्वमतेन न भवति मुक्तो जन्मस्य तेन सोऽहं हंसो ब्रह्मो वाहं शुद्धानन्दस्तत्त्वपरोऽहम् अद्वैतोऽहं सङ्गविहीने चेन्द्रियवात्मनि निखिले लीने शङ्कर किङ्कर मा कुरु चिन्तां चिन्तामणिना विरचितमेतत् यः सद्भक्त्या पठति नित्यं ब्राह्मणि लीनो भवति सत्यम् इति श्रीचिन्तामणि विरचितं गौरीशाष्टकं सम्पूर्णम्। विबुधाधिपते जिनेशकान्ते वदनाभाजितयामिनीशकान्ते नवकुण्ड विराजमानदन्ते नलिना